डीडी न्यूज पर। भारत वेलकम्स द वर्ल्ड टू अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य युग्म इत्याख्य सम्मेलन विशेषे कुर्यात् प्रतिभागं। सम्मेलने सम्मिलिताः भवेयुः प्राशासनिकाः, शिक्षा जगत् सम्बद्धाः, उद्योग नवाचारपराः च जनाः। प्रधानमंत्री तावत् उपस्थितं जनसमूहं तत्रत्यं सम्बोधयेत्। भारते चिकित्सकीय सीमापार गमनपत्रम् अवलम्ब्य आगताः पाकिस्तान नागरिकाः अद्य भारतं त्यक्तुं दृढतया आदिष्टाः। आदेशोल्लङ्घनकर्तारः स्वीकरिष्यन्ते भारते प्रविष्टाः अवैधवैदेशिकाः। बैसरन् इत्याख्योपत्यकायां कार्यरतम् ऊर्ध्वगामि रज्जुमार्गसञ्चालकं परिपृच्छेत् राष्ट्रीयान्वीक्षणाभिकरणम्। आतङ्क्याक्रमण दृश्यांककं ऋषि इत्याख्यं पर्यटकमपि परिपृच्छेत् एतत् अभिकरणम्। अन्ताराष्ट्रीय वार्तासु कैनेडा देशे साधारण निर्वाचनानुगुणं मतदानं प्रायः सम्पन्नं। सर्वेक्षणे पियरे पोलिएवर इत्येतः अग्रेसरः। लिबरल पार्टी इत्येतस्य प्रत्याशी मार्क कार्नी इत्यसौ। अथ क्रीडावार्तासु 14 वैभव सूर्यवंशी IPL इत्यत्र स्वीयोत्कृष्टप्रदर्शनबलात् सृष्टवान् इतिहासम्। 35 कन्दुकेषु रचितवान् असौ स्वकं प्रथमं शतकम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र आयोज्यमाने युग्म इत्याख्य सम्मेलन विशेषे प्रतिभागं कुर्यात्। अत्र अवसरे प्रधानमंत्री सम्बोधनमपि कुर्यात्। एतद्धि सम्मेलनं तादृशं प्रथमं महत्त्वपूर्णं नीतिगतं सम्मेलनमस्ति यत्र प्राशासनिकाः, शैक्षणिकक्षेत्रीयाः, उद्योगिनः अथ नवाचारसम्बद्धाः प्रमुखाः जनाः सहभागितां कुर्युः। एतस्मिन् कार्यक्रमे अनेकासां महत्त्वपूर्णपरियोजनानामपि समारम्भः भवेत्। भारते चिकित्सकीय सीमापार गमनपत्रम् अवलम्ब्य आगताः पाकिस्तान नागरिकाः अद्य भारतं त्यक्तुं दृढतया भारतप्रशासनेन आदिष्टाः सन्ति। आदेशोल्लङ्घनकर्तारः तावत् भारते प्रविष्टाः अवैधवैदेशिकत्वेन स्वीकरिष्यन्ते इति अवधातव्यम्। भारतं सततं स्वीयाः सैन्यक्षमताः वर्धयदस्ति। एतस्मिन्नेव क्रमे भारतीय नौसेनार्थं 26 राफेल विमानानां क्रयणार्थम् एकस्मिन् अन्तःप्राशासनिके सहमतिपत्रे भारत फ्रांस देशाभ्यां हस्ताक्षरणं कृतम्। प्रधानमंत्री रक्षामंत्री राजनाथ सिंह अथ फ्रांस देशस्य शस्त्रसम्पृक्तानां बलानां मन्त्री सेबेस्टियन लेकोर्नु इत्येषः च बृहत्तरे IGA इत्याख्ये सहमतिपत्रे हस्ताक्षरणं कृतवन्तौ। 22 संख्याकानाम् एकचालकक्षमतासमन्वितानाम् अथ 4 चालकद्वयक्षमतासमन्वितानां योद्धविमानानाम् एषा सहमतिः 63 सहस्रकोटिरूप्यकेषु जाता। सहमतौ तावत् प्रशिक्षणं, सम्बद्धानि उपकरणानि, शस्त्रप्रदर्शनाधृतानि यन्त्रादीनि च सम्मिलितानि सन्ति। अत्र हि भारतीयवायुसेनायाम् उपस्थितेभ्यः राफेल विमानगणेभ्यः अतिरिक्तानि उपकरणानि अपि सम्मिलितानि सन्ति। नवदिल्ल्याः नौसेनाभवने रक्षासचिवस्य राजेशकुमारसिंहस्य उपस्थित्यां भारतीयैः फ्रांसदेशीयैः च अधिकारिभिः सहमतिपत्राणां, विमानक्रयसम्बद्धानाम् आपूर्तिपत्राणाम् अथ शस्त्रापूर्तिपत्राणां च हस्ताक्षरितप्रतयः परस्परं विनिमयीकृताः। जम्मूकश्मीरे तावत् दुरापादितायाः पहलगामातङ्क्याक्रमणघटनायाः सन्दर्भे भारतस्य, भारतीयसेनायाः अथ सुरक्षाभिकरणानां विरोधे कुचक्रं कतिपयैः क्रियमाणमस्ति। भारतविरोधिन्यः काश्चन अभ्यन्तरजालीयाः प्रवृत्तयः चेष्टाः च भारतप्रशासनेन अभिज्ञाताः अपि। तत्र नाम साम्प्रदायिकीः मिथ्यासामग्रीः, निरर्गलभ्रामकतथ्यानि, मिथ्यावक्तव्यानि च प्रसारयितुं डॉन न्यूज, समा टीवी, जियो न्यूज इत्येताः वाहिनीः समेत्य पाकिस्तानदेशीयाः 16 यूट्यूब वाहिनीलेखाः
भारते साम्प्रतं निषिद्धाः सन्ति। यतः प्रशासनस्य दृष्टिः अधुना फेसबुक, इंस्टाग्राम प्रभृतिषु जनसञ्चारमाध्यमेषु अस्ति, यन्माध्यमैः भारतविषये भ्रामकविषयाः उपस्थाप्यमानाः सन्ति। सम्बद्धाः ताः लेखाः तावत् शीघ्रमेव पिहिताः भवेयुः इति ज्ञातव्यम्। पहलगामातङ्क्याक्रमणमालक्ष्य बीबीसी इत्येतस्याः वाहिन्याः प्रसारणविषये केन्द्रप्रशासनेन आक्षेपः विहितः अस्ति। बीबीसी इत्येतस्याः वाहिन्याः प्रतिवेदने आतङ्कवादिनः इति शब्दस्य स्थाने उग्रवादिनः इति शब्दः प्रयुक्तः आसीत्। अत एव एतं विषयम् अवलम्ब्य आक्षेपः एषः उत्थापितः। भाजपादलीयनेता राजीव चन्द्रशेखरः तावत् एतस्मिन् सन्दर्भे अवदत् यत् बीबीसी वर्ल्ड इत्येतां समेत्य अन्याभिः सर्वाभिः वैदेशिकवाहिनीभिः ज्ञातव्यं यत् तेषां भारते प्रसारणस्य अनुज्ञापत्रं भारतस्य नियमानां विधीनां च अधीनमस्ति। असौ विज्ञापितवान् यत् एताः वाहिन्यः स्वकीयान् पूर्वाग्रहान्, पक्षपाताश्रितं निरूपणादिकं च यदि तत्र आरभन्ते तर्हि एताभिः वाहिनीभिः भारतीयदर्शकानां यावती प्रबला व्याप्तिः अपि क्षीणा कृता स्यात् इति। It is very interesting because both these parties have been caught and exposed with their hypocritical politics, appeasement politics. Both these parties had decided for last 35 years it is better to ignore 610 families and their votes and instead appease a larger Muslim community vote bank. And both these parties, both the left and the Congress, were so busy trying to appease them that they forgot the legitimate rights, they forgot the pain and the torture, or they ignored the pain and torture of these 610 families. जम्मू कश्मीर प्रदेशे पर्यटकाः प्राकृतिकसौन्दर्यम् अनुभवितुं देशविदेशेभ्यः आगच्छन्ति। पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य अनन्तरम् अधुना शनैः स्थितिः तत्र सामान्या जायमाना अस्ति। तत्रत्यस्य प्राकृतिकस्य सौन्दर्यस्य अनुभूतये पर्यटकाः पुनरपि श्रीनगरस्य डल सरोवरं प्रति गमनं प्रारब्धवन्तः। अत्र ध्यातव्यं यत् डल सरोवरः श्रीनगरस्य प्रमुखम् आकर्षणकेन्द्रमस्ति इति। वस्तुतः डल सरोवरः विश्रान्तिनौकार्थम् अथ शिकारा इत्याख्य पारम्परिककाष्ठनिर्मितनौकार्थमपि प्रसिद्धः अस्ति इति अवधातव्यतथ्यम्। भाजपादलीयः वरिष्ठनेता रविशंकर प्रसादः पुनरपि कांग्रेस नेतृवृन्दं तदीय वक्तव्यानुगुणं विनिन्दितवान्। तदनुसारेण ते कांग्रेसदलीयाः नेतारः निरन्तरं देशस्य एकतायाः विरुद्धम् आतङ्कवादस्य समर्थने च निरर्गलवक्तव्यं प्रकाशयन्ति। कांग्रेस के कुछ बड़े बड़े नेता रोज क्या क्या बोल रहे हैं, क्यों बोल रहे हैं, और ये इसका पर्पस क्या है, हमें इन टिप्पणियों से बहुत ठेस लगी है। कर्नाटक के मुख्यमंत्री कांग्रेस नेता सिद्धरामैया ने कहा है जंग जरूरी नहीं है। 26 अप्रैल को भारत के खिलाफ उन्होंने कहा कोई जंग की जरूरत नहीं है, हम इस जंग के हक में नहीं है, हमें सख्त कदम उठाने चाहिए। चीफ मिनिस्टर है ना, और पाकिस्तान इसको पूरा प्ले कर रहा है। जो कांग्रेस के नेतागण यहां बोलते हैं, कांग्रेस सरहद के पार पाकिस्तानी टेलीविजन चैनल और उनके जर्नल्स इसका उपयोग करते हैं। राष्ट्रपतिभवनस्य गणतन्त्रमण्डपे ह्यः पद्मपुरस्काराणां वितरणकार्यक्रमः आयोजितं गतः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः 4 संख्याकान् पद्मविभूषणपुरस्कारान्, 10 पद्मभूषणपुरस्कारान्, 57 संख्याकान् च पद्मश्रीपुरस्कारान् प्रदत्तवती। आहत्य 71 संख्याकेभ्यः मान्यवरेभ्यः एते पुरस्काराः प्रदत्तं गताः। तावत् संस्कृतविदुषे आचार्याय गणेश्वर शास्त्री द्रविडवर्याय राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या पद्मश्री सम्माननं प्रदत्तवती। उत्तराखंड राज्ये द्वितीय राजभाषा स्वरूपं भजमानं संस्कृतं संरक्षितुं संवर्धयितुं च बृहत् पदक्षेपाः विधीयमानाः सन्ति। एतदन्तर्गतं राज्यप्रशासनं 1 लक्ष संख्याकान् जनान् चरणबद्धरीत्या प्रत्यक्षम् अध्यन्तर्जालमपि संस्कृतसम्भाषणगतं प्रशिक्षणं समेत्य अन्यानि कार्याणि अपि विधातुं सर्वथा तत्परमस्ति।
तत्र उत्तराखण्डे तावत् प्रतिजनपदम् एकः संस्कृतग्रामः स्थापयिष्यते। मुख्यमंत्री पुष्करसिंह धामी इत्यसौ उत्तराखण्ड संस्कृत अकादम्याः सामान्यसमितिसम्बद्धे 10मे समुपवेशने एतादृशान् निर्णयान् प्राख्यापयत्। मुख्यमन्त्रिणा अत्र विनिर्दिष्टं यत् प्रतिजनपदं संस्कृतस्थितेः समीक्षया सहैव प्रतिकार्यालयं नामपट्टिकादयः संस्कृतभाषायामपि भवेयुः इति अवधातव्यम्। संस्कृत हमारे राज्य की द्वितीय भाषा है राज्य की, और इसलिए संस्कृत यहाँ जन जन की भाषा बने। पहले चरण में हम 13 संस्कृत ग्राम प्रत्येक जनपद में बना रहे हैं। उसके बाद 95 ब्लॉक जो हमारे राज्य के हैं उन सभी ब्लॉकों में संस्कृत को हम लोग जन जन तक पहुँचाने का काम करेंगे। और तीसरे चरण में प्रत्येक गांव-गांव तक, घर घर तक संस्कृत पहुँचे, क्योंकि योग की भूमि, आयुष की भूमि, ऋषि मुनियों की भूमि और संस्कृत की भूमि कोई भूमि है तो यही देवभूमि है। हिमाचल प्रदेशं समेत्य उत्तराखण्डस्य द्वितीय राजभाषायाः संस्कृतस्य तावत् विशेषप्रसाराय योगायुर्वेदादीनामपि सहैव संवर्धनं क्रियमाणमस्ति। अत एव योगग्रामाः संस्कृतग्रामाः च स्थाप्यमानाः। एतदर्थं भाजपादलीयः नेता रवीन्द्र जुगरान इत्यसौ तावत् राज्यप्रशासनपदक्षेपं भृशं प्रशंसितवान्। जनरल खंडूड़ी के टाइम से संस्कृत को द्वितीय राजभाषा का दर्जा दिया गया था। माननीय मुख्यमंत्री जी ने इस संदर्भ में कवायद करी है, वो स्वागत योग्य है। और स्टेट को, राज्य को, शिक्षाविदों को, बुद्धिजीवियों को, आम नागरिकों को उत्तराखंड में संस्कृत को पुष्पित, पल्लवित करने के लिए, संरक्षित करने के लिए और आगे बढ़ाने के लिए देश और विश्व तक ये कैसे पहुंचे, इसके लिए संकल्प तो लेना पड़ेगा। संस्कृत देववाणी है और ये देवभूमि है। देवभूमि से ही देववाणी का प्रचार और प्रसार होना चाहिए। संस्कृत हमारी आर्थिकी को भी बहुत सुदृढ़ कर सकती है। संस्कृत गांव, संस्कृत ग्राम और योग ग्राम की जो कल्पना है, इसका जो कॉम्बिनेशन है, अगर हम इसको चलाएंगे तो हम एक अच्छे टूरिस्ट अट्रैक्शन का केंद्र भी बन सकते हैं। तो सरकार की कवायद इस ओर है, स्वागत। तावत् कैनेडा देशे नूतन प्रशासन संघटनार्थं तत्रत्या जनता ह्यः निर्वाचन प्रक्रियानुगुणं मतदानं विहितवती। एतस्मिन् मतदानक्रमे हाउस ऑफ कॉमन्स इत्येतस्य 43 संख्याकाः सदस्याः निर्वाचिताः भविष्यन्ति। तावत् साम्प्रतं सर्वेक्षणक्रमे मार्क कार्नी इत्यसौ पियरे इत्यतः तावत् अग्रेसरत्वं भजते। इंडियन प्रीमियर लीग इत्याख्ये प्रसिद्धे क्रिकेट क्रीडा समायोजने ह्यः राजस्थान रॉयल्स गुजरात टाइटन्स इत्येतयोः दलयोः मिथः स्पर्धा अभवत्। यत्र राजस्थान रॉयल्स इत्येतेन दलेन गुजरात टाइटन्स इत्येतत् दलम् 8 स्तोभरक्षापुरस्सरं पराजितम्। एतस्यां हि स्पर्धायां स्पर्धाक्रीडकरूपेण सम्मानेन वैभव सूर्यवंशी इत्यसौ सभाजितः जातः। 14 वर्षीयः वैभव सूर्यवंशी IPL इत्यत्र स्वीयोत्कृष्टप्रदर्शनबलात् इतिहासं ह्यः सृष्टवान्। तेन 35 कन्दुकेषु शतकम् अपि अर्जितम्। अद्य तावत् प्रतियोगितायां कोलकाता नाइट राइडर्स डेल्ही कैपिटल्स इत्येतयोः दलयोः मध्ये संघट्टः भवेत्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।